दशमस्कन्धः अथ सप्तत्रिंशोऽध्यायः 37 chapter रागम् अठाना श्रीशुक उवाच केशी तु कंसः प्रहितः कुरैर्मही महाहयो निर्जरयन्मनोजवः सटावधूताब्रविमानसङ्कुलम् कुर्वन्नभो हेशितभीषिताखिलः विशालनेत्रो विकटास्य कोटरो बृहत्कलो नीलमहाम्बुदोपमः दुराशय कंसहितं चिकीर्षुः प्रजंसनन्दस्य जगाम कम्पयन् तं त्रासयन्तं भगवान् स्वगोकुलं तद्देशितैर्वालनिगूर्णिताम्बुदम् आत्मानमादो मृगयन्तमग्रणी उपाह्वयत् सद्यनदन् मृगेन्द्रवत् सतं निशाम्याभिमुखो मुखेन कम्पिबन्धाभ्यद्रवत्यमर्शनः जगानपद्भ्यामरविन्दलोचनम् दुरासदः चण्डजवो दुरत्ययः तत्पञ्चयित्वा तमदोक्षजोरुषा प्रकृत्य दोर्भ्यः परिविद्य पादयोः सावक्यमुत्सृज्य धनुष्यतान्तरे यतोरगं दार्क्ष्यसुतो व्यवस्थितः स लब्धसङ्ख्यः पुनरुत्थितोरुषा व्यादाय केशीतरसा पदद्धरिम् सोऽप्यस्य वक्त्रे भुजमुत्तरं स्मयन् प्रवेशयामास यथोरगम्बिके दन्तानि भगवद्भुजस्पृशः ते केशिनस्तप्तमयस्पृशो यथा बाहुश्च तद्देहगतो महात्मनो यथा मयः संवृते उपेक्षितः समेधमानेन सकृष्टबाहुना निरुद्धवायुः चरणांश्च विक्षिपन् प्रस्विन्नगात्रः परिवृत्तलोचनः पपातलेण्डं विसृजङ्क्षितौयसुः तद्देहतः कर्कटिकापलोपमाद व्यरोपकाकृष्य भुजं महाभुजः अविस्पृतो यत्तहदारुत्स्मयैः प्रसूनवर्षैः दिविषद्भिरीडितः देवर्षिरुपसङ्गम्य भागवतप्रवरो नृप कृष्णमकृष्टकर्माणं रहसि एतदपाशत कृष्णकृष्णाब्रमेयात्मन् योगेशा जगदीश्वरा वासुदेवाखिलावास सात्वतां प्रवर प्रभो त्वमात्मा सर्वभूतानामेको ज्योतिरिवैतसाम् गूढो गुहाशयः साक्षी महापुरुष ईश्वरः आत्मनात्माशयः पूर्वं मायया सृजते गुणान् तैरिदं सत्यसङ्कल्पः सृजसि अत्सि अवसीश्वरः सत्त्वं भूधरभूतानां दैत्यप्रमदरक्षसाम् अवतीर्णो विनाशाय सेतूनां रक्षणाय च दृष्ट्या निगतो दैत्यो लीलयायं मया बुद्धिः यस्य हेषितसन्त्रस्ताः त्यजन्ति अनिमिषादिवम् चानूरं मुष्टिकं चैव मल्लानन्यांश्च हस्तिनं कंसं च निगतं द्रक्ष्ये परश्वो हनिते विभो तस्यानुशङ्कयवन मुराणां नरकस्य च पारिजातापहरणम् इन्द्रस्य च पराजयम् उद्वाहं वीरकन्यानां वीर्यशुल्कादिलक्षणम् मृगस्य मोक्षणं पापात् द्वारकायां जगत्पदे स्यमन्तकस्य च मणेः आदानं सगभाग्यया मृत पुत्र प्रदानं च ब्राह्मणस्य स्वदामदः पौण्ड्रकस्य वदं पश्चात् काशीपुर्याश्च दीपनं दन्तवक्तस्य निधनं चैतस्य तपः कृतौ यानि चान्यानि इन्द्रियाणि द्वारका आवसन् भवान् कर्ता रक्ष्याम्यहं तानि गेयानि कविभिर्भुवि अदते कालरूपस्य क्षपयिष्यो शपैक्ष्णो नमुष्यवै अक्षोहिणीनामिदनं रक्ष्यामि अर्जुन सारथेः विशुद्ध विज्ञानगणं स्वसंस्थया समाप्त सर्वार्थममोघवाञ्छितं स्वतेजसा नित्यनिवृत्तमाया गुणप्रवाहं भगवन्तमीमहे स्वामीश्वरं स्वाश्रयमात्ममाया विनिर्मित अशेष विशेषकल्पनं क्रीडात्तमध्यातमनुष्यविग्रहं ततोऽस्मि दुर्यं यतु वृष्टिसात्वदां श्रीशुकोवाच एवं कृष्णं भागवतप्रवरो मुनिः प्रणिपत्याभ्यनुज्ञातः एव तद्दर्शनोत्सवः भगवानपि गोविन्दः हत्वा केशिनवाहवे पशून् पालयत्पालैः प्रीतैर्वच सुखावगः एकदा ते पशून् पालाः चारयन्तो द्विसांशु चक्रुर्निलया निलायन क्रीडाः चोरपालापदेशतः तत्र कतिचित् चोराः पालाश्च कतिचित् नृपमेषायिताश्च तत्रैके विजगृहु अकुतो भयाः मयपुत्रो महामायो व्योमो गोपालवेश्तर्ग मेषायितान भोवाग प्रायश्चोरायितो बहून् गिरिधर्या विनिक्षिप्य नीतं महासुरः शिलया पितते द्वारं चतुःपञ्चावशेषितागः तस्य तत्कर्म विज्ञाय कृष्णः शरणदः सताम् गोपानयन्तं जिग्राह विकं हरिरिवौजसा
सनिजं रूपमास्थाय गिरीन्द्रसदृशं बली इच्छन् विमुक्तमात्मानं नाशक्नोद्ग्रहणातुरः तं निगृह्य अच्युतोदोर्व्यापादयित्वा महीतले पश्यता दिवि देवानावशुमारं ममारयत् गुहाभिधानं निर्विद्य गोपानिस्सारीकृच्छतः पूयमानसुरैर्गोपैः प्रविवेश स्वगोकुलम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे योमासुरवधो नाम सप्तत्रिंशोऽध्यायः। श्रीहरये नमः, श्रीहरये नमः, श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द